स्वाहायं चण्डिकायै अष्टाशङ्कुलिषित विश्वकर्मा दौतस्य वरसञ्चारनिर्मलं स्वाहायं चण्डिकायै अष्टान्येन रूपाणि तथा वित्तं चतुर्शनं अम्लानं प्रजां माला शिव शिवसितापरां स्वाहायं चण्डिकायै गणाः संकस्तभापुरे स्वाहायं चण्डिकायै मृदन्नष्टरन्ये तस्मिन् युद्धमहोत्सवे ततो देवी शूलेन गदया षट्त्रिष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास चैवन्यान् घण्टासुरविमोहितान् स्वाहायं चण्डिकायै असुरान् भूपाशेन बद्ध्वा चान्यान् न कर्षयन् केचिद्विधा कृतास्तीक्ष्णैः खड्गपादै तथा परे स्वाहायं चण्डिकायै विपोथितानि पातेन गदया भविष्येरते भीमश्च चतुर्धिरं मुसलेन भृशंहताः चण्डिकायै ताबूतैरगनागैश्वैरसुरैश्च वसुन्धरा आगम्या सा भवेत् तत्र यत्राभूत्स्महिषमहारणः स्वाहायं चण्डिकायै शोणितोघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसृज्य धृतकेशरः सर्वेभ्यो मनारीणाम् असूनीव विसिन्वति स्वाहायं चण्डिकायै दिव्या गणेश्च चण्डिकायै ओम जय श्री मार्कण्ड पुराणे श्रावणि मनमन्द्रै महाद्वितीयं तत्सत् सत्यासजमानस्य कामाः श्री दुर्गार्पणमस्तु समल श्रीदेवी अर्पणमस्तु। हरि ओम तत्सत्। हस्ते पुष्पं गृहीत्वा नमो भगवते दुर्गादेवीम् अभिचिन्तयेत्। ॐ उद्यद्भानुसहस्रकं दिमरुणां क्षमं शिरोमालिकां रक्तालिप्तपयोधरं जिपवटे विद्यामवेदीं वरं हस्तब्जे ददते नेत्रविलसत् चक्रारविन्दस्य देवी बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ भैरविदेव्यार्पणमस्तु। ॐ विष्णुराज स्वाहायं चण्डिकायै हन्यमानत्संयम् अवलोक्य महासुरः सेनानिश्चिक्षुरः गोपदं प्राप्य स्वाहायं चण्डिकायै बनाओ।